श्रीमन्नारायणीयम् अथ अष्टमस्कन्दः त्रिंशत् दशकं वामनावतारः शक्रेण संयति अतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रतुवधितोष्मा विक्रान्तिमान् बयनिलीन सुरां त्रिलोकीं चक्रेवशेष तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशात् अतिथिर्विषण्णा तन्काश्यपल् निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं मे भयोव्रताख्यं सा द्वादशाहमचर त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीन मतेरमुष्या श्यामश्चतुर्भुजवपुष्वयमा विरासीः नम्राचतामिहवत्तनयो भवेयम् गोप्यमधीक्षणमिति प्रलपन्न यासि त्वं काश्यपे तपसि सन्निदधदानीं प्राप्तोऽसि गर्भमधिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं श्रीकृष्णशरणं मम सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततुर्यघोषे बद्ध्वाञ्जलि जय जयेति नुत पितृभ्यां त्वं तत्क्षणे पटुतमं वटुरूपमाता तावत् प्रजापतिमुखैरुपनीयमौजी दण्डाजिनाक्षवलयादिभि अर्च्यमानः दे दीप्यमानवपुरीश त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधं गात्रेण भावमहिमोचित गौरवं प्राक् व्यावृम्बतेन धरणी चलयन्न यासि छत्रं परोष्मतिरणाथमिवादधानो दण्डं च दानमजनेष्विव सन्निधातुं तान् नर्मदोत्तरतटे हयमेथशालाम् आसेदुषि त्वयिरुचा तव रुद्धनेत्रैः भास्वान् किमे नु सनत्कुमारो योगीनु गोयमिति शुक्रमुखैशसङ्गे आनीतमासु भृगुभिर्महसा विभूतनी रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिज्य पादौ तत्तोयमन्म द्रुतमूर्धनि तीर्थतीर्थम् प्रह्लादवं शशतया क्रतुभिद्विजेषु विश्वासतोऽनु तदिरम् दिविजोऽपि लेभे यत्ते पदापो गिरिशस्य शिरोभिला्यं सत्वं विभो गुरुपुरालय पालयेता श्रीकृष्णशरणं मम सर्वत्र नामसंकी।